वामहस्तमहाकृच्छ्रदशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् हनुमानञ्जनीसूनुर्वायुपुत्रो महाबलः रामेष्टफाल्गुनसख पिङ्गाक्षो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः एवं 12 नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत् उल्लङ्घ्य सिन्धो सलिलं सलीलं यः शोकवह्निं जनकात्मजाया आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे।